मित्राणि नमो नमः। संस्कृतभारत्या सञ्चाल्यमानायाम् अभ्यासशृङ्खलायां कालबोधिनी इति पुस्तकस्य अभ्यासं वयं कुर्वन्तः आस्म। पूर्वतनपाठे वयं वर्तमानकालस्य तन्नाम लट् लकारस्य अभ्यासं कृतवन्तः। वयम् अस्मिन् पाठे भूतकालस्य अभ्यासं कुर्मः। भूतकाले लङ् लकारस्य प्रयोगः क्रियते। तस्य रूपाणि कथं भवन्ति इत्यादिकं वयम् इदानीं जानीमः। प्रथमम् एताम् आकाशवाणीवार्तां पठन्तु इत्यस्ति। इदानीं दूरदर्शनेन वार्ता प्रसार्यते, अतः एताम् आकाशवाणीवार्तां वा दूरदर्शनवार्तां वा भवन्तः शृण्वन्तु। इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः श्रीनिवासमूर्तिः। अद्य देहलीनगरे निर्वाचनम् अभवत्। सामान्यतः 60% मतदानं प्राचलत्। नगरस्य केषुचित् भागेषु वृष्टिः आसीत्, अतः तत्र बहवः जनाः मतदानं न अकुर्वन्। एकस्मिन् मतक्षेत्रे कोलाहलः अभवत्। तत्र आरक्षकाः 10 जनान् अगृह्णन्। किञ्चित् कालानन्तरं तान् बन्धमुक्तान् अकुर्वन् च। इंग्लैण्ड् देशस्य अध्यक्षः अद्य भारतम् आगच्छत्। तेन सह केचन मन्त्रिणः अपि आगच्छन्। देहलीनगरे विमानस्थानके प्रधानमन्त्री तेषां स्वागतम् अकरोत्। अनन्तरम् आगताः विदेशीयाः सर्वे राष्ट्रपतिभवने राष्ट्रपतिना अमिलन्। संसद्भवनमपि ते अपश्यन्। रात्रौ अनौपचारिककार्यक्रमे ते भारतीयशास्त्रीयसङ्गीतम् अशृण्वन्। भारतीयविज्ञानमन्दिरस्य वार्षिकोत्सवावसरे भाषमाणः डाक्टर् राजेन्द्रकुमारः अवदत् यत् प्राचीनभारतीयविज्ञानिनः अनेकान् वैज्ञानिकान् अंशान् न्यरूपयन्, किन्तु ते प्रचारं न ऐच्छन्। अतः ते विषयाः लुप्ताः अभवन्। अद्य तेषाम् अध्ययनं पुनरपि करणीयम् अस्ति इति। कोल्कातानगरे प्रवृत्तायां भारत-पाकिस्तान क्रिकेट् क्रीडायां भारतस्य जयः अभवत्। उत्साहमये वातावरणे भारतीयाः क्रीडापटवः सम्यक् अक्रीडन् इति वार्ताः। एतस्यां वार्तायां विद्यमानानि स्थूलाक्षरैः मुद्रितानि पदानि क्रियापदानां भूतकालरूपाणि, तन्नाम लङ् लकाररूपाणि। लङ् लकाररूपाणां विषये स्मरणीयं किञ्चिदस्ति। तदेव अत्र स्मरत इत्यत्र लिखितम् अस्ति। लङ् लकारस्य रूपेषु धातुतः पूर्वम् आकारः दृश्यते। प्रथमपुरुष एकवचनरूपस्य अन्ते इकारः च न दृश्यते। एतानि लङ् लकाररूपाणि पठन्तु। पठति, अपठत्, वदति, अवदत्, खादति, अखादत्,
गच्छति अगच्छत् लिखति अलिखत् पश्यति अपश्यत् क्रीडति अक्रीडत् धावति अधावत् धरति अधरत् नमति अनमत्। तर्हि लङ् लकाररूपाणि कथं भवन्ति इति वयं ज्ञातवन्तः। इदानीम् अन्यम् एकम् अभ्यासं कुर्मः। अधो दत्तानां भूतकालरूपाणि तन्नाम लङ् लकाररूपाणि लिखन्तु। गायति अगायत् पतति अपतत् रक्षति अरक्षत् क्षिपति अक्षिपत् यच्छति अयच्छत् तिष्ठति अतिष्ठत् नयति अनयत् भवति अभवत् स्पृशति अस्पृशत् गणयति। अगणयत्। इदानीम् अग्रिमः अभ्यासः। एतेषां वाक्यानां कालपरिवर्तनं कुर्वन्तु। वर्तमानकालतः भूतकालं प्रति परिवर्तनं करणीयम्। यथा लीला शालां गच्छति वर्तमानकालः, लीला शालाम् अगच्छत् भूतकालः। एवमेव अग्रेपि पठनीयम्। विजया गीतं गायति विजया गीतम् अगायत्। नागराजः वाक्यं वदति नागराजः वाक्यम् अवदत्। अरविन्दः मित्राय पत्रं लिखति अरविन्दः मित्राय पत्रम् अलिखत्। सुधा देवं नमति सुधा देवम् अनमत्। शङ्करः कदलीफलं खादति शङ्करः कदलीफलम् अखादत्। आपणिकः वस्तूनि यच्छति आपणिकः वस्तूनि अयच्छत्। जगन्मोहनः कन्दुकेन क्रीडति जगन्मोहनः कन्दुकेन अक्रीडत्। विष्णुदत्तः शिलाखण्डं क्षिपति विष्णुदत्तः शिलाखण्डम् अक्षिपत्। शिष्यः मातरं दृष्ट्वा हसति शिष्यः मातरं दृष्ट्वा अहसत्। नागराजः चित्रं पश्यति नागराजः चित्रम् अपश्यत्। एतावत्पर्यन्तं वयं लङ् लकारे एकवचनरूपस्य अभ्यासं कृतवन्तः। बहुवचनरूपं कथं भवति इति इदानीं पश्यामः। यथा बालकः पाठम् अपठत् एकवचने, बालकाः पाठम् अपठन् इति बहुवचने, बालिका गीतम् अगायत् बालिकाः गीतम् अगायन्। छात्रः मार्गे अधावत् छात्राः मार्गे अधावन्। अत्र ब विभागे विद्यमानेषु वाक्येषु क्रियापदानां बहुवचनरूपाणि प्रयुक्तानि सन्ति प्रथमपुरुषे। एतद्विषये इदानीम् अभ्यासं करिष्यामः। अधो दत्तानां लट् लकाररूपाणां लङ् लकाररूपाणि लिखन्तु। यथा पिबति
अपिबत् इति एकवचने, अपिबन् इति बहुवचने। अग्रे क्षालयति, अक्षालयत्, अक्षालयन्, गायति, अगायत्, अगायन्, नयति, अनयत्, अनयन्, खादति, अखादत्, अखादन्, क्षिपति, अक्षिपत्, अक्षिपन्, यच्छति, अयच्छत्, अयच्छन्, तिष्ठति, अतिष्ठत्, अतिष्ठन्, वदति, अवदत्, अवदन्, पाठयति, अपाठयत्, अपाठयन्, प्रेषयति। अप्रेषयत्, अप्रेषयन्। अग्रिमः अभ्यासः। एतेषां वाक्यानां वचनपरिवर्तनं कुर्वन्तु। एकवचनतः बहुवचनं प्रति। यथा कृषिकः ग्रामे अवसत्, कृषिकाः ग्रामे अवसन्। एषः उच्चैः अहसत्, एते उच्चैः आहसन्। सः नाटकम् अपश्यत्, ते नाटकम् अपश्यन्। महिला आभरणम् अधरत्, महिलाः आभरणम् अधरन्। सैनिकः देशम् अरक्षत्, सैनिकाः देशम् अरक्षन्। भवान् वाक्यानि अलिखत्, भवन्तः वाक्यानि अलिखन्। भवती विषयम् असूचयत्, भवत्यः विषयम् असूचयन्। बालकः मार्गे अपतत्, बालकाः मार्गे अपतन्। कर्मकरः पेटिकाम् अनयत्, कर्मकराः पेटिकाम् अनयन्। भक्तः देवम् अनमत्, भक्ताः देवम् अनमन्। अश्वः शीघ्रम् अधावत्, अश्वाः शीघ्रम् अधावन्। एतावत्पर्यन्तं वयं प्रथमपुरुषस्य अभ्यासं कृतवन्तः। उत्तमपुरुषे रूपाणि एवं भवन्ति: अहम् अवदम्, वयम् अवदाम, अहम् अतिष्ठम्, वयम् अतिष्ठाम, अहम् अगायम्, वयम् अगायाम। अत्र ब-विभागे विद्यमानेषु वाक्येषु क्रियापदानां बहुवचनरूपाणि प्रयुक्तानि सन्ति उत्तमपुरुषे। श्रीनिवासः वर्तमानकालं दृष्ट्वा भूतकालं स्मरति। भूतकालस्मरणे तस्य साहाय्यं कुर्वन्तु। अहं पठामि, अहम् अपठम्, सैनिकः रक्षति, अहम् न अरक्षम्, सः लिखति, अहम् अलिखम्, फलं पतति, अहम् अपतम्, माता आभरणं धरति, अहम् न अधरम्, यानं तिष्ठति, अहम् अतिष्ठम्, नर्तकी नृत्यति, अहम् न अनृत्यम्, सः मार्गे धावति, अहम् मार्गे
न अधावम् प्रिया गायति अहम् अगायम् मित्रं क्रीडति अहम् अक्रीडम् एतेषां वाक्यानां वचनपरिवर्तनं कुर्वन्तु एकवचनतः बहुवचनं प्रति बहुवचनतः एकवचनं प्रति वा परिवर्तनं कुर्वन्तु यथा अहं कथाम् अपठम् वयं कथाम् अपठाम अहं श्लोकम् अवदम् वयं श्लोकम् अवदाम अहं फलरसम् अपिबम् वयं फलरसम् अपिबाम अहं विपणिम् अगच्छम् वयं विपणिम् अगच्छाम वयं हिमालयम् अपश्याम अहं हिमालयम् अपश्यम् अहं नदीम् अतरम् वयं नदीम् अतराम अहं किमपि न अचोरयम् वयं किमपि न अचोरयाम वयं धनम् अगणयाम अहं धनम् अगणयम् अहं मित्राय पत्रम् अलिखम् वयं मित्राय पत्रम् अलिखाम अहं गृहं प्रति वस्तूनि अनयम् वयं गृहं प्रति वस्तूनि आनयाम वयं क्रीडाङ्गणे अक्रीडाम अहं क्रीडाङ्गणे अक्रीडम् लङ्लकारे केषाञ्चित् धातूनां रूपाणि विशिष्टानि भवन्ति तानि च करोति अकरोत् अकुर्वन् शृणोति अशृणोत् अशृण्वन् जानाति अजानात् अजानन् रोदिति अरोदीत् अरुदन् गृह्णाति अगृह्णात् अगृह्णन् इच्छति ऐच्छत् ऐच्छन् एतानि रूपाणि किञ्चित् विशिष्टानि भवन्ति अतः एतानि जागरूकतया प्रयोक्तव्यानि अग्रे आवरणे दत्तानां क्रियापदानाम् उचितं रूपं रिक्तस्थाने लिखन्तु यथा सेवकः परिश्रमं करोति सेवकः परिश्रमम् अकरोत् ते कार्यं करोति ते कार्यम् अकुर्वन् बालः श्लोकं शृणोति बालः श्लोकम् अशृणोत् आरक्षकः चोरं गृह्णाति आरक्षकः चोरम् अगृह्णात् शिशुः उच्चैः रोदिति शिशुः उच्चैः अरोदीत् बालकः फलम् इच्छति बालकः फलम् ऐच्छत् बालिका गीतं शृणोति बालिका गीतम् अशृणोत् अग्रिमः अभ्यासः वर्तमानकालसम्बद्धानि एतानि वाक्यानि लङ्लकारम् उपयुज्य लिखन्तु यथा अध्यापकः पाठयति अध्यापकः अपाठयत् पिता कार्यं सूचयति पिता
कार्यम् असूचयत्। अहं ग्रामं गच्छामि। अहं ग्रामम् अगच्छम्। सेवकाः कार्यं कुर्वन्ति। सेवकाः कार्यम् अकुर्वन्। वयं गीतं गायामः। वयं गीतम् अगायाम। माता पचति। माता अपचत्। कृषिकः कृषिकार्यं करोति। कृषिकः कृषिकार्यम् अकरोत्। छात्राः विषयं जानन्ति। छात्राः विषयम् अजानन्। अहं स्वप्नं पश्यामि। अहं स्वप्नम् अपश्यम्। वयं देवं नमामः। वयं देवम् अनमाम। भगिन्यः रङ्गवल्लीं लिखन्ति। भगिन्यः रङ्गवल्लीम् अलिखन्। अनुजः फलं खादति। अनुजः फलम् अखादत्। ताः वार्तां शृण्वन्ति। ताः वार्ताम् अशृण्वन्। वयम् अग्रिमे पाठे मेलिष्यामः। नमो नमः।